श्री गुरुभ्यो नमः। गुरुपूर्णिमायाः शुभावसरे सर्वेषां गुरूणां चरणारविन्देषु साष्टाङ्गप्रणामान् समर्पयित्वा गुरुगीता इति विषये किञ्चित् वक्तुम् इच्छामि। अस्माकं जीवने ये धर्माः पालनीयं वा आचरणीयं सन्ति ते सर्वेपि उपनिषत्सु इतिहासपुराणेषु च गुरुशिष्यसंवादरूपेणैव अस्माभिः लभ्यन्ते। गुरुगीता इति कृतिरपि तादृशमेव। श्रीवेदव्यासस्य स्कान्धपुराणस्य ब्रह्मसंहितायाम् उत्तरकाण्डे गुरुगीता वर्तते। 350श्लोकयुक्ता गुरुगीता उमामहेश्वरसंवादरूपेण भासते। एकदा कैलासे जगन्माता पार्वती शिवं प्रणम्य एवम् अपृच्छत्, विधिविष्णुमहेन्द्राः सदा भवन्तं नमस्कुर्वन्ति, त्वं कस्मै नमस्करोषि? तदा भगवान् महादेवः, हे पार्वती, त्वद्भक्त्यर्थं रहस्यात् रहस्यकं विषयं वदामि इति करुणापूर्वकम् उक्त्वा तस्यै गुरुतत्त्वं प्रबोधयत्। गुरुगीतायां परमेश्वरः गुरुमहिमां स्वयं प्रकटयन् मनुष्यस्य अध्यात्ममार्गे गुरोः स्थानं कीदृशम् इति विस्तारेण अवदत्। तस्याः अर्थगौरवकृत्याः किञ्चित् श्लोकान् शृण्वन्तः वयं गुरुस्मरणं कुर्मः। जपस्तपोव्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं भवेत् प्रिये। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः गुरोः पादोदकं सम्यक् संसारार्णवतारकं उकारश्चान्धकारो हीरुकारस्तेज उच्यते। अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः कर्मणा मनसा वाचा सर्वदा आराधयेत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जौ गुरुसन्निधौ। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदं मन्त्रमूलं गुरोर्वाक्यं मुक्तिमूलं गुरोः कृपा। नमः सर्वेभ्यः सहृदयेभ्यः नमस्कारः। गुरुपूर्णिमायाः अवसरे अस्माकं प्रिय अध्यापिकायै अस्माभिः प्रेषितं कार्यक्रमे इदं मम उपहरणं। कुतूहलेन भागं वोढुं भवन्तम् आह्वानं करोमि। भवतां मस्तिष्कस्य मन्थनं कर्तुम् एतत् मम प्रयत्नम्। अस्माकं पुराणेभ्यः वा पारम्पर्यविज्ञानसङ्ग्रहात् वा कतिपयप्रश्नाः पृच्छामि। लघुप्रश्नाः एव, निश्चयेन भवन्तः उत्तरं जानीयुः। आगच्छन्तु, आनन्दम् अनुभवामः। प्रथमः प्रश्नः, भगवतः विष्णोः दशावतारस्य नामान् वदन्तु। कस्मिन् अवतारे किं कृतवान् इत्यपि वदन्तु। नमस्कारः सर्वेभ्यः। अमरकोशः अमरसिंहः नामः एकः प्राचीनपण्डितः लिखितवान्। तस्मिन् 3 खण्डाः सन्ति। इदानीं सुशीला भगिनी दिग्वर्गात् किञ्चित् पठिष्यति। श्रीगुरुभ्यो नमः। अमरकोशः प्रथमकाण्डे दिग्वर्गः। सूरसूर्यार्यमादित्यद्वादशात्मदिवाकराः भास्कराः प्रभाकरविभाकराः भास्वद्विवस्वत् सप्ताश्वः हरितश्वोष्णरश्मयः विकर्तनार्कमार्तण्डमिहिरारुणभूषणः द्युमनिस्तरनिर्मित्रश्चित्रभानुर्विरोचनः विभावसुर्ग्रहपतिस्त्विषां पतिरहर्पतिः भानुर्हंसः सहस्रांशुस्तपनः सविता रविः पद्माक्षस्तेजसां राशिश्छायानाथस्तमिस्रः कर्मसाक्षी जगच्चक्षुर्लोकबन्धुस्त्रयीतनुः प्रद्योतनोदिनमणिः खद्योतो लोकबान्धवः इनो भगो धामनिधिश्चांशुमाल्यब्जिनीपतिः माठरः पिङ्गलो दण्डश्चण्डांशो पारिपार्श्वगाः सूरसूतोरुणो नूरुः काश्यपिर्गरुडाग्रजः परिवेशस्तु परिधिरुपसूर्यकमण्डले
किरणोस्रमयूखांशुगभस्तिघ्निरश्मयः भानुः करोमरीचिस्त्रिपुंसयोर्दीधितिस्त्रियां स्युप्रभारुग्रिचिस्त्विड्भाश्च विद्युतिदीप्तयः रोचिस्रोचिरुमे क्लीबे प्रकाशोद्योत आतपः कोष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वति तिग्मं तीक्ष्णं खरं तद्वन् मृगतृष्णामरीचिका। धन्यवादाः। प्रथमप्रश्नस्य उत्तरं पश्यामः वा? भगवतः नारायणस्य दशावताराः, अवतारकार्यस्य विवरणं च। दशावताराः मत्स्य, कूर्म, वराह, नृसिंह, वामन, परशुराम, राम, बलराम, कृष्ण, कल्कि। रामावतारानन्तरं कृष्ण बौद्ध कल्कि इत्यपि केचित् मन्यन्ते। मत्स्य अवतारे सर्वान् जीवान् प्रलयात् रक्षितवान्। कूर्म अवतारे क्षीरसमुद्रमन्थनाय मन्दरपर्वतस्य भरणं कृतवान्। वराह अवतारे हिरण्याक्षवधं, भूमादेव्याः रक्षणं च कृतवान्। नृसिंह अवतारे हिरण्यकशिपोः वधं, प्रह्लादस्य अनुग्रहं। वामन अवतारे त्रिविक्रमरूपधारणं, बलिचक्रवर्तेः गर्वभङ्गं। परशुराम अवतारे 21 क्षत्रियवंशनिग्रहं। रामावतारे रावणवधं। बलरामः कृष्णस्य ज्येष्ठः, प्रेमभक्ति श्रद्धा इत्यादि शिक्षितवान्। कृष्णावतारे कंस शिशुपालवधं। बुद्ध अवतारे इन्द्रियनियन्त्रणद्वारा मोक्षमार्गप्रदर्शनं। कल्कि अवतारः कलियुगे भविष्यत्काले दुष्टनिग्रहं, साधुसंरक्षणं, धर्मसंस्थापनं कर्तुम् आगमिष्यति। इदानीं द्वितीयप्रश्नः। भूमेः अधः स्थितं सप्तलोकानां नामानि क्रमेण वदन्तु। नमस्कारः। कटपयादि सांख्यविषये जानीमः वयं गणितशास्त्रस्य सागरे तु न, किन्तु कटपयादि सांख्यः उपयोगं कथं भविष्यति इति एकः उदाहरणात् अस्मान् राजेश्वरी भगिनी बोधयन्ति। शृणोतु। सर्वेषां कृते नमस्कारः। अहम् इदानीं किञ्चित् लघुविषयं कटपयादिसङ्ख्यानां सम्पर्के वदामि। अहम् एकं लघुसूत्रं नयामि। अत्र पश्यतु। केवलैः सप्तकं गुण्यात्। केवलैः सप्तकं गुण्यात्। प्रथमम् अस्माकं मनसि सप्तकम् इति शब्दस्य श्रुत्वा एव किम् आगच्छति? वयं सर्वे स्मरामः। प्रथमं सप्ताहः, 7 दिनाः सन्ति। अनन्तरं 7 ऋषयः अपि अस्ति। इन्द्रधनुः 7 वर्णाः सन्ति। धनोः 7 स्वराः अपि सन्ति। वयं सर्वे जानीमः। 7 कन्याः नाम 7 मातृकाः। एवं स्वामी, माहेश्वरी, कौमारी, वैष्णवी, वाराही, इन्द्राणी च चामुण्डेश्वरी इति वयं सर्वे जानीमः। अन्यदपि 7 समुद्राः, एवं 7 खण्डाः सर्वं सन्ति एव। किन्तु अन्यदपि अत्र वयं गणितशास्त्रे किम् इति पश्यामः। गणितशास्त्रे गुण इति वाक्यस्य शब्दस्य अर्थं
मल्टिप्लिकेशन् गुण अर्थ इति शब्दस्य अर्थं मल्टिप्लिकेशन् केवलैः सप्तकं गुण्यात् वयं सप्तभागः अर्थात् सप्तभागस्य दशमिकभागः किमिति पश्यामः डेसिमल् इक्वलेण्ट् आफ् 1/7 कथम् अत्र सम्बन्धः किम् इति वयं चिन्तयामः केवलैः सप्तकं गुण्यात् अर्थं सरलमस्ति कौण्ट् ओन्ली 7 अत्र पश्यतु कटकयादिसङ्ख्यानां विषये वयं जानीमः कादिनव टादिनव पादिपञ्चक यादि अष्टक क्षः शून्यम् इति अत्र क इति शब्दस्य एकं व चत्वारि लकारः ल त्रीणि एवं 340 इति मिलति वयं प्राप्नुमः इदानीं 1/7 इति सप्तमभागस्य सिद्धिः कः सिद्धिप्राप्तं कथं प्राप्नुमः वयम् इदानीं वयं सर्वे जानीमः किमपि सूत्रं वयं नेष्यामः चेत् तस्मिन् अनुवृत्तिरूपेण पूर्वमपि बहवः सूत्राणि सन्ति ते अपि आगच्छन्ति इति वयमपि जानीमः किल अत्र एवमेव 340 केन सह कया सह संख्या सह वयं गुणकार्यं करणीयं गुण इति मल्टिप्लिकेशन् 99 इति प्राप्नुमः तस्य उत्तरं किम् 1 4 2 8 5 7 इति मेलिष्यति किन्तु एवमेव वा 1/7 तस्य उत्तरं 142857 पुनरावर्तनं भवति पुनरावर्तनं भवति एव चलति 142857 142857 इति गच्छति अत्र पश्य 142 च 857 अर्थात् 240 तेन तया सह 57 वयं सङ्कलनं कुर्मः चेत् सङ्कलनम् अर्थात् एडिशन् कुर्मः चेत् किं मिलति 99 एव मिलति किल एडिशन् कृत्वा पश्यतु भवान् सर्वे भवत्याः सर्वे अतः 1/7 इति सप्तभागस्य उत्तरं केवलैः सप्तकं गुण्यात् इति सूत्रेण वयं स्मरणीयमेव तस्मात् अस्माकं 142853 मिलति एवं कथं मिलति अपि चेत् केवलं 142 स्मरति चेत् 99 कथम् आगच्छति 1 8 9 4 5 सङ्कलनं 9 2 च 7 सङ्कलनं 9 इति मिलति अन्यदपि रहस्यम् अस्ति अत्र पश्यतु 142857 तया सह सप्तस्य गुणः द्वितीयप्रश्नस्य उत्तरं
भूमेः अधः स्थितं सप्तलोकानां नामानि अतल वितल सुतल रसातल तलातल महातल पाताल। इदानीं तृतीयप्रश्नः। सप्तस्वराणां नामानि वदन्तु। सर्वेभ्यो नमो नमः। महाकवि कालिदासैः विरचिते कुमारसम्भवं महाकाव्ये पंचमात् सर्गात् चितम् अयं ब्रह्मचारी प्रसंगः। शीर्षकः शैलाधिराजतनया न ययौ न तस्थौ। दक्षयज्ञ प्रसंगे दक्ष प्रजापतेः पुत्री सती देवी स्वस्य पतेः शंकरस्य अपमानम् असह्य स्वतेजसा देहत्यागं करोति। महादेवः वैराग्येण हिमालय पर्वते केनापि कारणेन तपः यज्ञादीन् आचरितुम् आरभति। सती हिमवान् मेनयोः पुत्री भूत्वा हिमालये सम्भूय प्राप्तवयसि शंकरमेव पुनः प्राप्तुं स्वयमेव शिवस्य यज्ञे साहाय्यार्थं नियोजयति। अन्यत्र तारकासुरेण त्रस्ताः सुरगणाः तस्य निवारणार्थं चतुर्मुख ब्रह्मस्य निर्देशानुसारं कुमारस्य व्युत्पत्त्यार्थं शिवपार्वत्योः मेलनम् इच्छन्ति। कामदेवेन तपोभङ्गं कृते किञ्चित् विचलितः शिवः तस्य तृतीयं नेत्रम् उद्घाट्य मदनं भस्मीकरोति। अपि च तपोभङ्गेन ततः अन्यत्र गच्छति। रूपसौन्दर्येण महादेवं जेतुम् अशक्यम् इति ज्ञात्वा उमा गौरीशिखरे घोरे तपे निमग्ना भवति। तावता तत्र आगतं ब्रह्मचारिं सहर्षेण सादरेण च यथाविधि सत्कारम् आदरादित्यं कृते सः ब्रह्मचारी बालां सम्बोधयित्वा हितवचनं वदति। तयोः मध्ये संजातः प्रसंगः एव ब्रह्मचारी प्रसंगः। ब्रह्मचारी पार्वतीं तपसः कारणं पृच्छति। शिवस्य प्रीतिं प्राप्तुम् अपि च तं परिणेतुं गिरिजया कथं कठिनं तपश्चरितं किन्तु एतावता सिद्धिं न प्राप्तम् इति अपर्णायाः सखी सविवरं सखेदं विवृणोति। तपश्चर्येणेव कार्यसिद्धिं प्राप्तव्यं किल इति पार्वती तस्याः दृढनिश्चयं प्रतिपादयति। तदा ब्रह्मचारी शिवः तव कृते सूक्तः न सः अमङ्गलकरः इति गौर्याः पुरतः शिवस्य अवहेलनं दोषारोपणं च कथं करिष्यति इति इदानीं शृण्मः। अवस्तु निर्बन्ध परे कथं नुते करोयमामुक्त विवाह कौतुकः करेण शम्भोर्वलि वलयीकृताहिना सहिष्यते तत् प्रथमावलम्बनम्। यदा विवाहकाले भवत्याः मङ्गलहस्तसूत्रेण बद्धम् अयं करं यदा सर्पेण भूषितेन शम्भोः करेण गृह्यते तदा तत् प्रथमावलम्बनं कथं त्वं सहिष्ये? अग्रे यद्वापि भवतु प्रथमं करग्रह दुस्सह एव। त्वमेव तावत् परिचिन्तयस्वयं कदाचिदेते यदि योगमर्हतः वधूदुकूलं कलहंसलक्षणं गजाजिनं रोणित बिन्दुवर्षि च। कलहंसचिह्नैः भूषितैः दुकूलैः शोभन्ति भवत्याः अन्वयं रक्तैः आर्द्रैः गजाजिनधारिणा साकं कथं वा भवितुमर्हति? अयुक्तरूपं किमतः परं वद त्रिनेत्रवक्षः तवापि यत् स्तनद्वयेऽस्मिन् हरिचन्दनास्पदे पदं चिताभस्मरजः करिष्यति। भवती स्वस्याः वक्षस्थले यत्र सदा हरिचन्दनं लेपयति तत्र त्र्यम्बकस्य आलिङ्गनेन चिताभस्मरजं
निधास्यति किम् अन्यत् इतोपि अयुक्तं किं भवितुम् अर्हति इयं च तेन्या पुरतो विडम्बना यदूढया वारणराजहार्यया विलोक्य वृद्धो क्षमधिष्ठितं त्वया महाजनस्मेरमुखो भविष्यति विवाहानन्तरं राजगजम् आरुह्य गन्तुं योग्य त्वं यदा वृद्धवृषभम् आरुह्य गच्छति तदा तत् विडम्बनं दृष्ट्वा साधुजनः भवतीं परिहसन्ति वपुर्विरूपा क्षमलक्ष्य जन्मता दिगम्बरत्वेन निवेदितं वसु वरेषु यद्बालमृगाक्षि मृग्यते तदस्ति किं यस्तमपि त्रिलोचने शिवः विरूपाक्षः यतः तस्यौ अक्षिणे विरूपौ तस्य कुलमपि न ज्ञायते सः निर्धनः अतः दिगम्बरः कन्या वरयते रूपं माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति मिष्टान्ने इतरे जनाः इति लोकोक्तिः शिवस्य समीपे एकः गुणलक्षणः अपि नास्ति अतः अयं परिणेतुम् अयोग्यः इति द्विजेन प्रतिकूलवचनैः शिवस्य निन्दनं क्रियते सति कोपेण अधरौ कम्पमानौ रक्ताक्षिणी कुटिलौ भ्रूभ्यां पार्वती शिवस्य गुणगानं कृत्वा तस्य समर्थनं करोति। भवान् हरं वस्तुतः किञ्चिदपि न जानाति। शिवः लोकसामान्यः अचिन्त्यहेतुकः। मन्दाः महात्मानां चरितं दूषयन्ति। विपत्प्रतीकारपरेण मङ्गलं निषेव्यते भूतिसमुत्सुकेन वा जगच्चरण्यस्य निराशिषः सतः किमेभिराशोपहतात्मवृत्तिभिः मङ्गलगन्धमाल्यादिकम् अनर्थपरिहारार्थेन ऐश्वर्यस्य कामेन वा लोके सेव्यते। शिवः सर्वमङ्गलः। जगतशरण्यस्य शिवस्य निराभिलाषा भवति। अकिञ्चनः सन् प्रभवः स सम्पदां त्रिलोकनाथः पितृसद्मगोचरः स भीमरूपः शिव इत्युदीर्यते न सन्ति यातार्त्यवितः पिनाकिनः। अकिञ्चनः भूत्वापि सः सम्पदां दातुं प्रभवः। श्मशानवासी भूत्वापि सः त्रिलोकनाथः। भयङ्कराकारः भूत्वापि सः सौम्यरूपी शिवः। लोकोत्तरमहिम्ना निर्लेपस्य यथा कथञ्चित् अवस्थानं न दोषाय। विभूषणोद्भासि पिनद्दभोगी वा गजाजिनालम्बिदुकूलधारी वा कपाली वा स्यादथवेन्दुशेखरं न विश्वमूर्तेरवधार्यते वपुः। विश्वमूर्तेः शिवस्य शरीरं भूषणैः उद्भासतः स्यात् अथवा भुजङ्गैः सज्जितं भवतु। गजचर्माम्बरैः वा दुकूलैः वा अवलम्बितं स्यात्। सः ब्रह्मशरकपालं वा इन्दुशेखरं धरतु। अष्टमूर्तेः सर्वं सम्भवितुम् अर्हति। तदङ्गसंसर्गमवाप्य कल्पते ध्रुवं चिताभस्मरजो विशुद्धये तथा हि नृत्याभिनयक्रियाच्युतं विलिप्यते मौलिभिरम्बरौकसाम्। शिवस्य अङ्गस्य स्पर्शेन चिताभस्मः निश्चयेन विशुद्धतां प्राप्नोति। अत एव ताण्डवनृत्ये निरतस्य महादेवस्य शरीरात् पतितं भस्मं स्वर्गवासिनः देवाः अपि स्वस्याः शिरसि धरन्ति। असम्पदस्तस्य वृषेण गच्छतः प्रभिन्नदिग्वारणवाहनो वृषा करोति पाता उपगम्य मौलिना विनिद्रमन्दाररजोरुणाङ्गुली।
दरिद्रस्य वृषभारूढस्य शिवस्य पादौ मदभरित ऐरावतम् आरुह्य गच्छतः देवेन्द्रः अपि स्वस्य मुकुटयुक्तशिरेण प्रणमति। अपि च अन्धाराणां कल्पतरुकुसुमानां रजोभिः तस्य अङ्घ्रि अरुणरागं प्राप्नुवन्तौ। अतः वृषारोहणे को दोषः? विवक्षता दोषमपिच्युतात्मना यैकमीशं प्रति साधु भाषितं यमामनन्ति आत्मभुवोऽपि कारणं कथं स लक्ष्यप्रभवो भविष्यति। भ्रष्टः दूषणं वक्तुम् इच्छतः अपि सन् त्वया ईशं प्रति एकं साधु भाषितं यम् ईश्वरं ब्रह्मणः अपि कारणम् इति विद्वांसः वदन्ति तादृशस्य अनादेः ईश्वरस्य जन्मं कथं वा कोऽपि ज्ञायेत। भवतु अलं विवादेन त्वया सह ईश्वरः यथा श्रुतः अशेषं तथा विदः भवतु। मम मनसि तु तस्य कृते शृङ्गारभावः एव वर्तते। सखी, अयं भटुः पुनः किमपि वक्तुम् इच्छति हि तस्य उत्तरोष्टः स्फुरितः दृश्यते। तम् इतः निवार्यताम्। यतः पूज्यान् यः अपवदति न केवलं सः किन्तु यः शृणोति सः अपि पापभाग् भवति। अथवा अहमेव इतः गमिष्यामि। एवं प्रकारेण शिवस्य समर्थनं कुर्वती कोपेन कम्पमाना सा बाला यस्याः वक्षसः वल्कलं स्खलितं ततः अन्यत्र गन्तुं स्वयमेव उद्युक्ता। तत्क्षणे एव ब्रह्मचारी शिवः निजरूपं धृत्वा पार्वत्याः हस्तं गृह्णाति। तं वीक्ष्य वेपतुमती सरसाङ्गयष्टिः निक्षेपणाय पदमुद्धृतमुद्वहन्ति मार्गाच्चलव्यतिकराकुलितेव सिन्धुः शैलाधिराजतनया नययौ नतस्थौ। तं महादेवं दृष्ट्वा देव्याः सात्विकभावोदयः जातः। अन्यत्र स्थापितुम् उद्धृतं पदम् उद्वहन्ती पार्वती मार्गे पर्वतेन अवरुद्धा आकुलिता संभ्रमिता नदी इव इदानीं लज्जया न गन्तुं न च स्थातुम् अपि शक्ता। मार्गाच्चलव्यतिकराकुलितेव सिन्धुः शैलाधिराजतनया नययौ नतस्थौ। अद्य प्रभृत्य वनताङ्गि तवास्मि दासः क्रीतस्तपोभिरिति वादिनि चन्द्रमौलौ। अह्नाय सा नियमजं क्लममुत्ससर्ज क्लेशफलेन हि पुनर्नवतां विधत्ते। प्रीतः शिवः अवदत्, हे अवनतांगी पार्वती, अद्य आरभ्य अहं तव तपोभिः क्रीतः दासः अस्मि। कार्यसिद्ध्या पार्वती तपोजन्यं सर्वं क्लेशं सद्यः एव विस्मृतवती इति महाकविकालिदासैः विरचिते कुमारसम्भवं महाकाव्ये पंचमे सर्गे ब्रह्मचारी प्रसंगः। तृतीय प्रश्नस्य उत्तरं। सप्तस्वराणां नामानि षड्जं, ऋषभं, गान्धारं, मध्यमं, पञ्चमं, धैवतं, निषादम्। इदानीं चतुर्थः प्रश्नः। अष्टाङ्गयोगस्य अष्ट अङ्गाः काः क्रमेण वदन्तु। अस्माकं जीवने प्रार्थनाः प्रामुख्यं वहन्ति इति भारतीय सनातन धर्मस्य मान्यता अस्ति। प्रत्येकः मनुष्यः स्वकीयं जीवने कदाचिदपि प्रार्थनां निश्चयेन कृतवान् इति निश्चप्रचम्। यः प्रार्थनां कृतवान् सः प्रार्थनायाः फलं प्राप्तवान् अपि निश्चप्रचम्। प्रार्थनायाः प्रामुख्यं किम् इति महालक्ष्मीः भगिनी वदति, शृण्मः। प्रार्थनायाः प्रामुख्यम्।
अस्माकं जीवने बहवः दुःखाः विविधाः कष्टाः च सन्ति। शारीरिककष्ट दुःखनिवारणार्थं वयं वैद्यस्य समीपे गत्वा तस्य सहायं कुर्मः। भवकष्टात् अस्मान् बहवः महन्तः अपि च भगवतः प्रार्थना एव रक्षन्ति। महात्मनः अस्मान् प्रार्थनायाः विधयः दत्तवन्तः। तत्र द्वौ मतौ स्तः। एकमत वदति ईश्वरस्य प्रार्थना मोक्षाय एव। अन्यत् वदति अस्माकम् उत्तरदायित्वम् अस्माकं परिवारस्य कृते तेषां सफलतायां कृते अपि वयम् ईश्वरस्य प्रार्थनां करणीयम् इति। प्रार्थना आवश्यकी। श्रीमद्भगवद्गीतायामपि श्रीकृष्णः अर्जुनं वदति चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। चतुर्विधाः जनाः भगवतः प्रार्थनां कुर्वन्ति। प्रथमं ये आर्ताः सन्ति, ये दुःखेन कष्टेन पीडिताः, ये शारीरिक वा मानसिक वा भवितुमर्हति, तेषां कष्टान् निवारणार्थम् अथवा कष्टान् न्यूनीकरणार्थं प्रार्थयन्ते। द्वितीयवर्गः अस्ति जिज्ञासुः मनुष्याः, ये परमसत्यस्य अन्वेषणं कुर्वन्ति, ते अपि प्रार्थयन्ते। तृतीयम् अर्थार्थिनः, ये आर्थिकसम्पन्नाः सन्ति किन्तु इतोपि अधिकं सांसारिकसुखस्य कृते ते प्रार्थयन्ते। सुखेन जीवनव्यापनं करणीयम्, अपि च अन्येषां सहायं कर्तुं सक्षम भवितुम् अपि ते प्रार्थयन्ते। अन्ततो गत्वा चतुर्थं ज्ञानीजनाः, ये ज्ञानोपार्जनं कृतवन्तः, ज्ञानं प्राप्नुवन्तः, ते जानन्ति ईश्वरस्य उपरि किमपि नास्ति इति, सर्वम् ईश्वरमयं। तेऽपि वासुदेवः सर्वम् इति ज्ञात्वा एव प्रार्थयन्ते। यदि सन्तोषजनक उपकरणानि समीपे सन्ति किन्तु यस्य मनोबुद्धिः सम्यक् विकसितः न, सः कदापि शान्तिं न प्राप्नोति। कामक्रोधलोभमोहमदमात्सर्य एताभिः यस्य मनः बद्धः अस्ति, सः मनुष्य अपि कदापि शान्तिं न प्राप्नोति। यथा घटे छिद्र भवति चेत् तस्मात् कथं जलं निर्गच्छति, तथैव सांसारिकवस्तूनि अपि व्यर्थानि। अतः प्रथमं वयम् ईश्वरस्य करुणां प्राप्तुम् अस्माकं मनसि विद्यमानानि आसक्तयः मलानि च निवारणाय प्रार्थना अपेक्षिता। चतुर्थप्रश्नस्य उत्तरं यम नियम आसन प्राणायाम प्रत्याहार ध्यान धारणा समाधिः इति अष्टाङ्गयोगक्रममस्ति। दशावतारस्तुतिः written by a great saint Sri Vadiraja Swami. He had composed a lot of shlokas and granthas and lived for 120 years and propagated Dvaita philosophy. This verse is written in the chandas called Ashwadhati, meaning the meter is such that it resembles the rhythm made by the hoofs of the horses while it's running. It goes like this. प्रोष्टीश विग्रह सुनिष्ठीवनोदत विशिष्टाम्बुचारि जलदे कोष्ठान्तराहित विचेष्टागमौग परमेष्टिडितत्वमवमाम् प्रेष्टार्कसूनुमनुचेष्टार्थमात्वमिद तिष्ठो युगान्तसमये स्तेष्टात्मशृङ्गधृत काष्ठाम्बुवाहनवराष्टापदप्रभतनु। उत्तमं भामा। तत्र किम् उक्तं प्रथमपादे?
अस्मिन् श्लोके श्रीवादिराजस्वामिनः मत्स्यरूपी परमात्मानं मां रक्षतु इति प्रार्थयति। मत्स्यरूपस्य वर्णनं करोति। प्रथमपादे किं वदति चेत् बृहत् मीनशरीरः यस्य अस्ति सः जलदौ अस्ति। तज्जलं कथम् अस्ति चेत् विशिष्टजलचरप्राणिनः सन्ति तादृशसमुद्रे अस्ति। द्वितीयपादे किं वदति रमा? तत्र परमेष्टि ईडित सर्वाणि पदानि अपि सम्बुद्धौ सन्ति। परमेष्टि इत्युक्ते चतुर्मुखब्रह्मणा सह स्तुत्यः। ब्रह्मा कथमस्ति चेत् कोष्ठान्तर आहित तस्य उदरे स्थापितवान् अस्ति। किं विचेष्टागमगौ आगम ओघः सर्वाणि वेदानि तस्य उदरे स्थापितवान् अस्ति। तादृश ब्रह्मणा स्तुत्यः मत्स्यरूपी परमात्मा इति वदति वादिराजस्वामिनः। तृतीयपादे किम् अस्ति बामा? तृतीयपादे किं वदति चेत् प्रलयकाले सूर्यस्य पुत्रः वैवस्वतमनुः सृष्टिकार्यनिमित्तम् एकं नौकायां सर्वाणि पदार्थानि स्थाप्य यथा वैवस्वतमनुः आगतवान् तम् अपि मत्स्यरूपी परमात्मा रक्षितवान्। चतुर्थपादे किं वदति रमा? अष्टापदप्रभथनो इति सम्बोधयति। अष्टापद इत्युक्ते स्वर्णः इत्यर्थः। स्वर्णमय कान्तियुक्तः तस्य शरीरः। पुनः आत्मविदाम् अतीष्टः। आत्मवित् हेमा भगिनी पाठितवती तकारान्त पुल्लिङ्गशब्दः। आत्मविदाम् इत्युक्ते ब्रह्मज्ञानिनाम् अति प्रियतमः एषः। तादृश परमात्मा त्वं माम् अव मां रक्षतु इति आहत्य मत्स्यरूपी परमात्मानम् उद्दिश्य प्रथमश्लोकः वर्तते। एतादृश भगवान् मां रक्षतु इति सः प्रार्थयति। गुरुपूर्णिमा निमित्तम् एतद् श्लोकं समर्पयितुम् अत्यन्त सन्तोषम् अनुभवामः। हेमा भगिन्यै दीर्घ आयुः आरोग्यम् अपि ईश्वरं ददातु इति प्रार्थयामः। धन्यवादः। ओम श्री गणेशाय नमः। ओम श्री गुरुभ्यो नमः। यो ब्रह्मानं विददाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तम्हदेवमात्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। ओम नमः शिवाय गुरवे सच्चिदानन्दमूर्तये निष्प्रपञ्चाय शान्ताय निरालम्बाय तेजसे। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति अकृतकृतेन तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत्। समित्पानि श्रोत्रियं ब्रह्मनिष्ठं तस्मै स विद्वानुपसंज्ञाय सम्यक् प्रशान्तचित्ताय समान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां तत्त्वतो ब्रह्मविद्यां। ते तमर्चयन्तस्त्वं हि नः पिता यो अस्माकम् अविद्यायाः परम्परां तारयसीति। नमः परमऋषिभ्यो नमः परमऋषिभ्यः। यस्य देवे परा भक्तिः यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः प्रकाशन्ते महात्मनः प्रकाशन्ते महात्मनः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।